नमः। ओम आं श्री शते लक्ष्मी च पदनाभहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्यातं मायुश्रण्यिकाणां मुम्बयिकाणां मैघाणां श्री महालक्ष्मी नमः। ओम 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 अम्बे अंबिके अंबालिके नमानदिकशना ससवका सुभद्रिकां काम्पीलवासिनी माम अंबिकायै नमः। ओम अंबिकायै नमः। ओम अंबिकायै नमः। ओम अंबिकायै नमः। ओम लक्ष्मीनारायणाभ्यां नमः। ओम उमापति महेश्वराभ्यां नमः। ओम आं वाणी हिरण्यगर्भाभ्यां नमः। ओम सची पुरंदराभ्यां नमः। ओम माता पितृकमलेभ्यो नमः। ओम इष्टदेवताभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम ग्राम देवताभ्यो नमः। ओम स्थान देवताभ्यो नमः। ओम वासुदेवताभ्यो नमः। ओम आम एतत् कर्म प्रधान देवताभ्यो नमः। ओम आं सर्वेभ्यो देवेभ्यो नमः। ओम आं सर्वेभ्यो तीर्थेभ्यो नमः। ओम आं सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम आं सिद्धिबुद्धिपतये सिद्धश्रीमन्मः।